మరియు శ్రీ వెంకటేశ్వర భక్తి ఛానల్ ద్వారా చూస్తున్నటువంటి భక్త ప్రజానీకానికి శ్రీ పద్మావతి అమ్మవారి ఆశీస్సులు. కళ్యాణోత్సవం జరుగుతున్నంతసేపు భక్తులు అర్చకులు చేసేటువంటి కార్యక్రమాన్ని మనసా వాచ కర్మణ ప్రశాంతమైనటువంటి మనస్సుతో స్వామివారిని అమ్మవారిని చూస్తూ ఈ యొక్క కార్యక్రమాన్ని చూసి తరించండి. కళ్యాణోత్సవం జరిగినంతసేపు ఒకరితో ఒకరు మాట్లాడుకోకుండా ప్రశాంతముగా ఈ యొక్క కళ్యాణోత్సవాన్ని తిలకించి మీ యొక్క జన్మను చరితార్థం చేసుకోండి. మేము సంకల్పం చెప్తాము. సంకల్పం చెప్పినప్పుడు మీ యొక్క గోత్రనామములు, మీకు కావలసినటువంటి యొక్క వారి యొక్క గోత్రనామములు కూడా మనస్సులోనే స్మరించుకుంటూ అమ్మవారిని ధ్యానించండి. శ్రీ గురుభ్యో నమః. హరి ఓం. శుక్లాంబరధరం విష్ణుం ద్విజవర్ణం చతుర్భుజం ప్రసన్నవదనం ధ్యాయే సర్వవిఘ్నోపశాంతయే. యశద్రదవక్తాక్షపారిసజ్జాపరిష్ఠితం విఘ్నం నిఘ్నం చ దదతం విశ్వక్షేణం సమాక్షయే. గోవింద గోవింద గోవింద. అద్య శ్రీ భగవతో మహాపురుషస్య ఆద్య బ్రహ్మణా విజయ ప్రాప్తే శ్వేతవరాహ కల్పే వైవస్వతమన్వంతరే కలియుగే ప్రథమపాదే జంబోద్వీపే భర్తవర్షే భర్తఖండే మేరోః అశ్విన్నవర్తమానే వ్యవహారకే చాంద్రమానేన ప్రభవాది సత్య సంవత్సరాణాం మధ్యే శ్రీ క్రోధీనామ సంవత్సరే దక్షిణాయనే గ్రీష్మ ఋతు ఆషాఢమాసే కృష్ణపక్షే నవమ్యాయాం వాసరః వాసరస్తు ఇందువాసరస్తాయాం శుభనక్షత్ర భరణీ నక్షత్రయుక్తాయాం శుభనక్షత్ర శుభయోగ శుభకరణ ఏవం గుణ విశేషణ విశిష్టాయాం అస్యాం శుభతిథౌ శ్రీ భగవదాజ్ఞాయ భగవత్కైంకర్యరూపం శ్రీమన్నారాయణ ప్రీత్యర్థం శ్రీ భోగశ్రీనివాసమేత శ్రీ పద్మావతి దివ్యశ్రీ చరణారవిందయోః రాజరాష్ట్ర అభివృద్ధ్యర్థం లోకక్షేమాభివృద్ధ్యర్థం సర్వేషాం మహాజనానాం క్షేమశ్రైర్వేద విజాయిరారోగ్య అష్ట ఐశ్వర్యాభివృద్ధ్యర్థం ధర్మార్థకామమోక్ష చతుర్విలబలపురుషార్థసిద్ధ్యర్థం ఇష్టకామ్యార్థసిద్ధ్యర్థం మనోవాంఛదా ఫలపూర్ణఫలసిద్ధ్యర్థం రాజద్వారి సర్వకార్యానుకూల సిద్ధ్యర్థం శ్రీ పద్మావతి పరిపూర్ణ కటాక్ష సిద్ధ్యర్థం శ్రీ పద్మావతి దివ్య శ్రీ చరణారవిందయోః ప్రాతఃకాల కళ్యాణోత్సవంగ ఆచార్యముఖేన కారయిష్యే. पवमानः पवित्रेण विचर्षणिः यः पोता स पुनातु मा पुनन्तु मा देव जनाः पुनन्तु मनबोधिया पुनन्तु विश्व आयवः जातवेदः पवित्रवत् पवित्रेण पुनाहि मा शुक्रेण देवदीद्यत् अग्ने क्रत्वा क्रतो गुम्रणो यत्ते पवित्रमर्चिषे अग्ने विततमन्तरा ब्रह्मतेन पुनीमहे उभाभ्यां देव सवितः पवित्रेण सवेन च इदं ब्रह्म पुनीमहे वैश्वदेवी पुनते देव्यागात् यस्यै बह्वेस्तनुवो वेदपृष्ठाः तजामदन्तः सधमाद्येषो वयज्ञस्यामपतयोरयीणाम् वैश्वानरो रश्मिभिर्मा पुनातो वातः प्राणेन शिरोमयो भूः द्यावा पृथिवी पयसा पयोभिः ऋतावरी यज्ञिये मा पुनेताम् बृहत्। हवामद्या च मृळया त्वामावस्वराज तत्त्वायामि ब्रह्मणा वन्दमानस्तदाशास्ते यजमानो हविर्भिः हेळमानो वरुणेह बोध्युरसग्न समानायुः प्रमोषेः पुन्नोः अग्नेवरुणस्य विद्वान् देवस्य हेलो अवयासि श्रेष्ठाः यजेष्ठो वह्नेदमश्वशो जानो विश्वाद्वेषाज्ञस्य प्रमोमुध्यस्मद् सत्पन्नो अग्नेवमो भवो तेन दिष्ठो अस्या उषसो व्युष्टौ अवयक्ष्वनो वरुणज्ञरराणो मेघर्मलिकज्ञ सुहवो नयधि महेमोषु मातरज्ञा सुव्रतानामृतस्य पत्नीमवासे हुवेमा त्ववेक्षत्रामजरन्ते मुरोचज्ञ सुशर्माण मदे दिग्ज्ञ सुप्रणेतम् सुत्रामाणं पृथिवेन्द्यामनेहसज्ञ सुशर्माणमदे दिग्ज्ञ सुप्रणेतिं दैवेन्नावज्ञस्मरित्रामनागसमस्रवन्ते मारोहे मा स्वस्तये सुनावमारोहे यमस्रवन्ते मनागसं शतारित्राज्ञस्वस्तये अनामित्रावरुणाघृतैर्गव्योधिमुक्षतं मध्वारजाज्ञासि सुक्रतो प्रबाहवासु जीवसेन नो गव्योधिमुक्षतं घृतेन आमाजने श्रवयदैव नाश्रुतं मे मित्रावरुणा हवेमा षण्णो भवन्तु वाजिनो हवेषु देवतातमितद्रवस्वर्गाः जम्भयन्तो हिमृतज्ञरक्षाज्ञशिसनेम्यस्मद्योय वह्नमे वाः तेनो अर्वन्तो हवनश्रुतो हवं विश्वे शृण्वन्तु वाजिनो मितद्रवः सहस्रसा मेधसा ता इवात्मना महो धनज्ञसमिथेषु जभ्रिरे वाजे वाजे वद वाजिनो नो धनेषु विप्रा अवतारतज्ञाः अस्य मध्वः पिबदमादयध्वं तृप्तायातपथिभिर्देवयानैः समिद्धो अग्निः समिधासु समिद्धो वरेण्यः गायत्रे छन्द इन्द्रियन्द्रवर्गौर्वयो दधुः। तनो न पाच्छोरदस्तनोपाश्च सरस्वते उष्ण्यः छन्द इन्द्रियन्दित्यवाट् योर्वयो दधुः लीलाभिरग्निरेढ्यः सोमो देवो अमर्त्यः अनुष्टुप्छन्द इन्द्रियं पञ्चाविर्गौर्वयो दधुः स्वबर्हिरग्निः पोषण्वांस्तेर्न बर्हिरमर्त्यः बृहते छन्द इन्द्रियन्द्रे वत्सो गौर्वयो दधुः स्वबर्हिरग्निः पोषण्वांस्तेर्न बर्हिरमर्त्यः बृहते छन्द इन्द्रियन्द्रे वत्सो गौर्वयो दधुः दुरो देवेर्दिशो महेर्ब्रह्मा देव बृहस्पतेः पङ्क्तिश्छन्द इहेन्द्रियं तुर्यवाड् गौर्वयो दधुः उषे यह्वे सुपेशसा विश्वे देवा अमर्त्याः तृष्टुप्छन्द इहेन्द्रियं पष्ठवाड् गौर्वयो दधुः देव्याहोदाराभिषजेन्द्रेण सयुजा युजा जगते छन्द इन्द्रियमानड्वान् गौर्वयो दधुः तिस्रगिला सरस्वते भारते मरुतो विषाः विराट् छन्द इहेन्द्रियं धेनुर्गौर्नवयो दधुः त्वष्टातुरेपो अद्भुत इन्द्राग्ने पुष्टिवर्धना द्विपदा छन्द इन्द्रियमुक्षा गौर्नवयो दधुः क्षमिता नो वनस्पतिः सविता प्रासुबन्भगम् ककुप्छन्द इहेन्द्रियं वशा वेहद्वयो दधुः स्वाहा यज्ञं वरुण स्वक्षत्रो भेषजं कारत् अतिच्छन्द इन्द्रियं बृहदृषभो गौर्वयो दधुः वसन्तेन ऋतुना देवावसवस्त्रवृता स्तुताः रथन्तरेण तेजसा हविरिन्द्रे वयो दधुः ग्रीष्मेण ऋतुना देवा रुद्राः पञ्चदश स्तुताः बृहता यशसा बलज्ञा हविरिन्द्रे वयो दधुः वर्षाभरः ऋतुना दित्यास्तोमे सप्तदश स्तुताः वैरूपेण विशौजसा हविरिन्द्रे वयो दधुः शारदेन ऋतुना देवा एकविघ्नशर्भवस्तुताः वैराजेन श्रिया श्रियज्ञ हविरिन्द्रे वयो दधुः हेमन्तेन ऋतुना देवास्त्रेणवे मरुतस्तुताः बलेन शुक्वरे सहो हविरिन्द्रे वयो दधुः शैशिरेण ऋतुना देवास्त्रयस्तृज्ञ क्षेमृतास्तुताः सत्येन रेवते क्षत्रज्ञ हविरिन्द्रे वयो दधुः होता यक्षत्समिधाग्निमिळस्पदेष्विनेन्द्रज्ञ सरस्वती मजोधूम्रोणगोधूमे कुबाले भेषजं मधु सष्पैर्न तेजा इन्द्रियं वयः सोमः परेस्वता घृतं मधुव्यन्वाज्यस्य दुर्यज होता यक्षत्तनो न पात् सरस्वती मभिर्मेषो न भेषजं पथा मधुमता भरन्नश्विन द्रायवेयम् बदरैरुपवाकाभिर्भेषजं दोक्माभिः पयः सोमः परेस्वता घृतं मधुव्यन्वाज्यस्य होदर्यजाम्। होताय क्षण्णरोषज्ञ सन्ननग्नहुम्पतिज्ञ स्वराया भेषजं मेषः सरस्वती विषग्रथो न चन्द्र्यश्विनो अर्वप इन्द्रस्य वीर्यम् बदारैरुपवागाभिर्भेषजन्तोक्माभिः पयस्वामः परिश्रुता घृतं माधुर्यन्वाज्यस्य होतर्यजा होतायक्षदिलेलित आजुह्वानः सरस्वती मिन्द्रं बलेन वर्धयन् वृषभेण यवेन्द्रियमश्विनेन्द्राय भेषजम् यवः कर्कन्धोभिर्मधुलाजैर्नमासरं पयस्वामः परिश्रुता घृतं मधु यन्वाज्यस्य होतर्यजा होतायक्षद्बर्हिरोर्णं मृदा विषङ्ना सत्या भिषजाश्विनाश्वा शिशुमते भिषग्धेनु सरस्वते भिषक् दुह इन्द्राय भेषजं वयस्वामः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होतायक्षद्दुरोदिशः कवश्यो न व्यचस्वति रश्मिभ्यो न दुरोदिश इन्द्रो न रोदसे दुघे दुहे धेनो सरस्वत्यश्विनेन्द्राय भेषजम् शुक्रन्न ज्योतिरिन्द्रियं वयस्वामः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होतायक्षत्सुपेश शोषेण समञ्जाते सरस्वत्यात्विषिमिन्द्रेण भेषजम् शेनो नरजसा हृदा श्रियाणमासरं वयस्वामः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होतायक्षद्दैव्या होताराभिषजाश्विनेन्द्रन्न जागृवे विमानक्तन्न भेषजैः सोषज्ञ सरस्वते भिषक्सिसेन दुह इन्द्रियम् पयस्वामः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होतायक्षत्तिस्रो देवेर्न भेषजन्त्रयस्त्रिधातवोपसो रूपमिन्द्रे हिरण्ययमश्विनेलो न भारते वाचा सरस्वती मह इन्द्राय दुह इन्द्रियम् पयस्वामः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होतायक्षत्सुरेतसमृषभन्नर्यापसंवष्टारमिन्द्रमश्विना भिषजन्न सरस्वते मोजो न ज्योतिरिन्द्रियं वृको नरभसो भिषक् यशस्वराय भेषजज्ञश्रियानमासरं वयस्वामः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होतायक्षद्वनस्पतिज्ञशमितारज्ञशतक्रतुं भीमन्नमन्युज्ञ राजानं व्याघ्रन्नमसाश्विना भामज्ञ सरस्वते भिषगिन्द्राय दुह इन्द्रियं वयस्वामः परिश्रुता घृतं मधुव्यन्वाज्यस्य होतर्यजा होतायक्षदग्न्यज्ञस्वाहाज्यस्य स्तोकानाज्ञस्वाहा मेधसां पृथक् स्वाहा छागमश्विभ्याज्ञ स्वाहा मेषज्ञ सरस्वत्यै स्वाहा ऋषभमिन्द्राय सिंहाय सहस इन्द्रियज्ञ स्वाहाज्ञन्नभेषजज्ञ स्वाहा सोमामिन्द्रियम् स्वाहेन्द्रज्ञसूत्रमानज्ञ सवितारं। परोणं भिषजां पतिज्ञस्वाहा वनस्पतिं प्रियं पाथो न भेषजम् स्वाहा देवा आज्यपाजोषाणो अग्निर्भेषजं पयस्वामः परिस्रुता घृतं माधुर्यन्वाज्यस्य होतर्यजा होदा यक्षदश्विनोच्छागस्य वपाय मेधसो जुषेताज्ञहविर्होतर्यजा होदा यक्षत्सरस्वतीं मेषस्य वपाय मेधसो जुषताज्ञहविर्होतर्यजा होता यक्षदिन्द्रमृषभस्य वपाय मेधसो जुषताज्ञहविर्होतर्यजा होता यक्षदश्विनौ सरस्वतीमिन्द्रज्ञसूत्रमाणमिमे सोमाः सुरामाणश्छागैर्नमेषैर्षभैः सुताः षष्पैर्नतोक्माभिर्वाजैर्महस्वन्तो मदामासरेण परिष्कृताः शुक्राः पयस्वन्तो मृताः प्रस्थितावो मधुश्च्युतस्तानश्विना सरस्वतेन्द्रस्तुत्रामा रत्रः जुषन्ताज्ञ सौम्यं मधु पिबन्तो मदन्तो व्यन्तो होतर्यजा होता यक्षदश्विनोच्छागस्य हविषा आत्ता मध्यमध्यतो मेद उद्धृतं पुरा द्वेषोभ्यः पुरा पौरुषेया गृभः घस्तान्नोनघासे अज्राणाप्रथमानाज्ञ सुमक्षरोणाज्ञशतरुद्रियाण अग्निष्वात्तनां पिवोपवसनानां पार्श्वतश्रोणितश्रितमत उत्सादतो गादङ्गादवत्तानां करत एवाश्विना जुषेताज्ञहविर्होतर्यज होता यक्षत्सरस्वतीं मेषस्य हविषा आवायदद्यमध्यतो मेद उद्धृतं पुरा द्वेषोभ्यः पुरा पौरुषेया गृभः घसन्नोनं घासे अज्राणां यवस प्रथमानाज्ञ स्वमत्क्षराणाग्शतरुद्रियाणामग्निष्वात्तानां पिवोपवसनानां पार्श्वतश्रोणितश्रितमत उत्सादतोऽङ्गा दङ्गातवत्तानां करदेवज्ञ सरस्वते जुषताज्ञहविर्होतर्यजा होता यक्षदिन्द्रमृषभस्य हविष आवाय दद्यमध्यतो मेधवद्भृतं पुरा द्वेषोभ्यः पुरा पौरुषेया गृभः घसन्नोनघासे अज्राणां यवस प्रथमानाज्ञ सुमत्क्षराणाग्शतरुद्रियाणामग्निष्व तानां पिवोपवसनानां पार्श्वतश्रोणितश्रितमत उत्सादतोऽङ्गा दङ्गातवत्तानां करदेवमिन्द्रो जुषताज्ञहविर्होतर्यजा होता यक्षद्वनस्पतिमभिः पिष्टतमया रभिष्ठया रशनया धीता यत्राश्विनोच्छागस्य हविषः प्रिया धामानि यत्र सरस्वत्या मेषस्य हविषः प्रिया धामानि यत्रेन्द्रस्य ऋषभस्य हविषः प्रिया धामानि यत्राग्नेः प्रिया धामानि यत्र सोमस्य प्रिया धामानि यत्रेन्द्रस्य सुत्राम्णः प्रियाधामाने यत्र सवितुः प्रियाधामानि यत्र वरुणस्य प्रियाधामानि यत्र वनस्पतेः प्रिया पाथाग्नसि यत्र देवानामाज्यपानां प्रियाधामानि यत्राग्नेर्होतः प्रियाधामानि तत्रैतान् प्रस्तुत्येवोपावस्रक्षत् अभियैव कृत्वी करदेवं देवो वनस्पतिर्जुषदाग् हविर्होतर्यजा होतायक्षदग्न्यग्नस्फुटकृतमयो लग्निरश्विनो छागस्य हविषः प्रियाधामान्ययाट् सरस्वत्यामेषस्य हविषः प्रियाधामान्ययालिन्द्रस्य वृषभस्य हविषः प्रियाधामाने अया लग्नः प्रियाधामान्ययाट् सोमस्य प्रियाधामान्यय इन्द्रस्य सुत्राम्नः प्रियाधामाने अया अट्सवितुः प्रियाधामान्ययाट् वरुणस्य प्रियाधामान्ययाट् वनस्पतेः प्रियापाथाग्नसि अया देवानामाज्यपानां प्रियाधामाने यक्षादग्नेर्होतः प्रियाधामाने यक्षस्वं महिमानमाय जता मे ज्यायिषः कृणोतु स्व अध्वरा जातवेदाजुषदा अग्नाहविर्होतर्यज देवं बर्हिः सरस्वती सुदेवमिन्द्रे अश्विना तेजो न चक्षो रक्षो बर्हिषा दधुरिन्द्रियं वासुवने वसुधेयस्य व्यन्तो यजा देवेर्द्वारो अश्विना भिषजेन्द्रे सरस्वती प्राणन्न वीर्यन्न सिद्वारो दधुरिन्द्रियं वासुवने वसुधेयस्य व्यन्तो यजा देवी उषासा अश्विना सुत्रामेन्द्रे सरस्वती बलन्न वाचमास्य उषाभ्यां दधुरिन्द्रियं वासुवने वसुधेयस्य व्यन्तो यजा देवी जोष्ठे सरस्वत्यश्विनेन्द्रमवर्धयन् श्रोत्रर्णकर्णयोर्यशो जोष्ठेभ्यां दधुरिन्द्रियं वासुवने वसुधेयस्य व्यन्तो यजा देवी ऊर्जाहुते दुघे सुदुघेन्द्रे सरस्वत्यश्विना भिषजावतः शुक्रन्न ज्योतिस्तनयो राहुते धत्त इन्द्रियं वासुवने वसुधेयस्य व्यन्तो यजा देवा देवानां भिषजा होतारा इन्द्रमश्विना वषट्कारे सरस्वती पिषन्न हृदय मतिं होत्रभ्यां दधुरिन्द्रियं वासुवने वसुधेयस्य व्यन्तो यजा देवीस्तिस्रस्तिस्रो देवीरश्विनेला सरस्वती शोषण्णमध्येनाभ्यामिन्द्राय दधुरिन्द्रियं वासुवने वसुधेयस्य व्यन्तो यजा देव इन्द्रो नराषज्ञसस्त्रिवरोधः सरस्वत्या श्वेभ्यामीयते रथाः प्रेतो न रूपममृतं जनित्रमिन्द्राय त्वष्टा दधदिन्द्रियाणि वसुवने वसुधेयस्य व्यन्तो यजा देवो देवैर्वनस्पतिर्हिरण्यपर्णो अश्वेभ्याज्ञ सरस्वत्या स्वपिप्पल इन्द्राय पच्यते मधु ओजो न ज्योतिर्षभो न भामं वनस्पतिर्नो दधदिन्द्रियाणि वसुवने वसुधेयस्य व्यन्तो यजा देवं बर्हिर्वारेति नामध्वरेस्तेर्न अश्वेभ्यामोर्णं मृदा सरस्वत्या स्योनमिन्द्रते सदाः। ईशाये मन्यज्ञ राजानं बर्हिषा दधुरिन्द्रियं वासुवने वसुधेयस्य व्यन्तयजा। देवो अग्नेष्वटकृद्देवान्यक्षद्यथा यथज्ञ होतारा इन्द्रमश्विना वाचा वाचज्ञ सरस्वती मग्नज्ञ सोमज्ञ स्वेष्टकृत् स्वेष्ट इन्द्रस्वत्रामा सविता वरुणोऽभिषगिष्टो देवो वनस्पति स्वेष्टा देवा अज्यपाः। स्वेष्टो अग्निरग्निना होता होत्रे स्वेष्टकृद्यशो न दधदिन्द्रियमोर्ज मपचितिज्ञस्वधां वसुवने वसुधेयस्य व्यन्तयजा। अग्निमद्याहोतारमवृणेतायं यजमानः पचन् भक्तेः पचन् पुरोलाशान् भद्रन्नश्विभ्याञ्छागज्ञ सरस्वत्यै मेषमिन्द्राय ऋषभाम् सुन्वन्नश्विभ्याज्ञ सरस्वत्या इन्द्राय सुत्राम्णे सुरासोमान् सोपस्था अद्य देवो वनस्पतिरभवदश्विभ्या छागेन सरस्वत्यै मेषेणेन्द्राय ऋषभेण अक्षज्ञस्तान्मे दस्तः प्रतिपचतागृभि शतावे वृधन्त पुरोळाशैरपुरश्विना सरस्वतेन्द्रसुत्रामा सुरासोमान् त्वामद्यर्षार्षयर्षेणान्नपादवृणेतायै यजमानो बहुभ्य आसङ्गतेभ्य एष मे देवेषु वसुवार्या यक्षत इति ताया देवा देवदानान्यदुस्तान्यस्मा आच शाश्वाच गुरस्वेषितश्च होतरसे भद्रवाच्याय प्रेषितो मानुषः सोक्तवाकाय सूक्ता ब्रूहि। तेजोसि ॐ अग्ना विष्णु इत्यग्ना विष्णु सजोषसेति सा जोषसा इमाः वर्धन्तु वा अं गिरः द्युम्नैः वाजेभिः एति गतं वाजः च मे प्रसव इति प्रसवः च मे प्रयतिरिति प्रयतिः च मे प्रसितिरिति प्रसितिः च मे गीतिः च मे क्रतुः च मे स्वरः च मे श्लोकः च मे श्रावः च मे श्रुतिः च मे ज्योतिः च मे सुवः च मे प्राण इति प्राणः च मे अपान इत्यपानः च मे व्यान इति विअनः च मे असुः च मे चित्तं च मे आधीतमित्याधीतं च मे वाक् च मे मनः च मे चक्षुः च मे श्रोत्रं च मे दक्षः च मे बलं च मे ओजः च मे सहः च मे आयुः च मे जरा च मे आत्मा च मे तनूः च मे शर्म च मे वर्म च मे अंगानि च मे अस्थानि च मे परोगुंषि च मे शरीराणि च मे ज्यैष्ठ्यं च मे आधिपत्यमित्याधिपत्यं च मे मन्युः च मे भामः च मे अमः च मे अम्भः च मे झेमा च मे महिमा च मे वरिमा च मे प्रथिमा च मे वर्ष्मा च मे द्राघुया च मे वृद्धं च मे वृद्धिः च मे सत्यं च मे श्रद्धेति श्रद्धा च मे जगत् च मे धनं च मे वशः च मे त्विषिः च मे। क्रीडा च मे मोदः च मे जातं च मे जनिष्यमाणं च मे सूक्तमिति सूक्तं च मे सुकृतमिति सुकृतं च मे वित्तं च मे वेद्यं च मे भूतं च मे भविष्यत् च मे सुगमिति सुगं च मे सुपथमिति सुपथं च मे ऋद्धं च मे ऋद्धिः च मे क्लुप्तं च मे क्लुप्तिः च मे मतिः च मे सुमतिरिति सुमतिः च मे शं च मे मयः च मे प्रियं च मे अनुकाम इत्यनुकामः च मे कामः च मे सौमनसः च मे भद्रं च मे श्रेयः च मे वस्यः च मे यशः च मे भगः च मे द्रविणं च मे यन्ता च मे धर्ता च मे क्षेमः च मे धृतिः च मे विश्वं च मे महः च मे संविदिति संवित् च मे ज्ञात्रं च मे सूः च मे प्रसूरिति प्रसूः च मे सीरं च मे लयः च मे ऋतं च मे अमृतं च मे अयक्ष्मं च मे अनामयत् च मे जीवातुः च मे दीर्घायुत्वमिति दीर्घायुत्वं च मे अनमित्रं च मे अभयं च मे सुगमिति सुगं च मे शयनं च मे सुषेति सुषा च मे सुदिनमिति सुदिनं च मे ऊर्क च मे सूनृता च मे पयः च मे सः च मे घृतं च मे मधु च मे सग्धिः च मे सपीतिरिति सा पीतिः च मे कृषिः च मे वृष्टिं च मे जैत्रं च मे औद्भिद्यमित्यौद्भिद्यं च मे रयिः च मे राजः च मे पुष्टं च मे पुष्टिः च मे बिभ्विति विभु च मे प्रभ्विति प्रभु च मे बहु च मे भूयः च मे पूर्णं च मे पूर्णतरमिति पूर्णतरं च मे अक्षितिः च मे पूयवाः च मे अन्नं च मे अक्षुत च मे व्रीहयः च मे यवाः च मे माषाः च मे तिलाः च मे मुद्गाः च मे खल्वाः च मे गोधूमाः च मे मसुराः च मे प्रियङ्गवः च मे अणवः च मे श्यामकाः च मे नीवाराः च मे अश्मा च मे मृत्तिका च मे गिरयः च मे पर्वताः च मे सिकताः च मे वनस्पतयः च मे हिरण्यं च मे अयः च मे सीसं च मे त्रपु च मे श्यामं च मे लोहं च मे अग्निः च मे आपः च मे वीरुधः च मे ओषधयः च मे कृष्णपच्यमिति कृष्णपच्यं च मे अकृष्णपच्यमित्यकृष्णपच्यं च मे ग्राम्याः च मे पशवः आरण्याः च यज्ञेन कल्पन्तां वित्तं च मे वित्तिः च मे भूतं च मे भूतिः च मे वसु च मे वसतिः च मे कर्म च मे शक्तिः च मे अर्थः च मे एमः च मे इतिः च मे गतिः च मे अग्निः च मे इन्द्रः च मे सोमः च मे इन्द्रः च मे सविता च मे इन्द्रः च मे सरस्वती च मे इन्द्रः च मे पूषा च मे इन्द्रः च मे बृहस्पतिः च मे इन्द्रः च मे मित्रः च मे इन्द्रः च मे वरुणः च मे इन्द्रः च मे त्वष्टा च मे इन्द्रः च मे धाता च मे इन्द्रः च मे विष्णुः च मे इन्द्रः च मे अश्विनौ च मे इन्द्रः च मे मरुतः च मे इन्द्रः च मे विश्वे च मे देवाः। इन्द्रः च मे पृथिवी च मे इन्द्रः च मे अन्तरिक्षं च मे इन्द्रः च मे द्यौः च मे इन्द्रः च मे दिशः च मे इन्द्रः च मे मूर्धा च मे इन्द्रः च मे प्रजापतिरिति प्रजापतिः च मे इन्द्रः च मे अगुंशुः च मे रश्मिः च मे अदाभ्यः च मे अधिपतिरित्यधिपतिः च मे उपागुंशुरित्युपागुंशुः च मे अन्तर्याम इत्यन्तः यामः च मे ऐन्द्रवायव इत्यैन्द्रवायवः च मे मैत्रावरुण इति मैत्रावरुणः च मे आश्विनः च मे प्रतिप्रस्थान इति प्रतिप्रस्थानः च मे शुक्रः च मे मन्थी च मे आग्रयणः च मे वैश्वदेव इति वैश्वदेवः च मे ध्रुवः च मे वैश्वानरः च मे ऋतुग्रहा इत्युर्तुग्रहाः च मे अतिग्राह्या इत्यतिग्राह्याः च मे ऐन्द्राग्न इत्यैन्द्र अग्नः च मे वैश्वदेव इति वैश्वदेवः च मे मरुत्वतीयाः च मे माहेन्द्र इति माहा इन्द्रः च मे आदित्यः च मे सावित्रः च मे सारस्वतः च मे पौष्णः च मे पात्नीवत इति पात्नीवतः च मे हारियोजन इति हारियोजनः च मे युद्धः च मे बर्हिः च मे वेदिः च मे धिष्णियाः च मे। ॐ संज्ञानं विज्ञानं प्रज्ञानं जानदभिजानत् संकल्पमानं प्रकल्पमानमुपकल्पमानमुपक्लुप्तं क्लुप्तं श्रेयो वसीय आयत् सम्भूतं भूतं चित्रः केतुः प्रभानाभान् सम्भान् ज्योतिष्मागस्तेजस्वानातपग्स्तपन्नभितपन् रोचनो रोचमानः शोभनः शोभमानः कल्याणः। ब्रध्मः च मे बर्हिः च मे वेदिः च मे धिष्णियाः च मे सृचः च मे चमसाः च मे ग्रावाणः च मे स्वरः च मे उपरवा इत्युपरवाः च मे अधिशवणे इत्यधिसवने च मे द्रोणकलश इति द्रोणकलशः च मे वायव्याणि च मे पूतभृदिति पूतभृत् च मे आग्निध्रमित्याग्निध्रं च मे हविर्धानमिति हविः धानं च मे गृहाः च मे सदः च मे पुरोडाशाः च मे पचताः च मे अवभृथ इत्यवभृथः च मे स्वगाकार इति स्वगाकारः च मे। प्राणः च मे अश्वमेध इत्यश्वमेधः च मे पृथिवी च मे अदितिः च मे दितिः च मे द्यौः च मे शक्वरीः अङ्गुलयः दिशः च मे यज्ञेन कल्पन्ता ऋक् च मे सोम च मे ऋक् च मे साम च मे स्तोमः च मे यजुः च मे दीक्षा च मे तपः च मे ऋतुः च मे व्रतं च मे अहोरात्रयोरित्यहः रात्रयोः वृष्ट्या। ॐ यो दीक्षामतिरेचयति सप्ताहं प्रचरन्ति सप्तवैशीर्षण्याः प्राणाः प्राणादीक्षा प्राणैरेव प्राणान् दीक्षामवरुन्धे पूर्णाहुतिमुत्तमाञ्जुहोति सर्पं वै पूर्णाहुतिः सर्पमेवाप्नोति अथो इयं वै पूर्णाहुतिः अस्यामेव प्रतितिष्ठति। ॐ नारायणाय विद्महे वासुदेवाय धीमहि तन्नो विष्णुः प्रचोदयात् स्वाहा। ॐ महादेव्यै च विद्महे विष्णुपत्न्यै च धीमहि तन्नो लक्ष्मीः प्रचोदयात् स्वाहा। Shri Venkatapati Alamelu మంగయు కలిసి ఉన్నారు తమకమున పెండ్లికిని. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కలిసి ఉన్నారు తమకమున పెండ్లికిని. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. బాసికములు కట్టరో పై పై దంపతులకు శేషపాలందియరో చేతులకును. సూసకాల పేరంటాండ్లు శోభాన పాడరో సూసకాల పేరంటాండ్లు శోభాన పాడరో మోసపోక ఇట్టే ముహూర్తమడుగరో. అదే శ్రీ వెంకటపతి అలమేలు మంగయును కలిసియున్నారు తమకమున పెండ్లికిని. వెంకటపతి అలమేలు.